मैग्नेट्स पश्यन्तु मैग्नेट्स कतिविधाः मैग्नेट्स अयस्कान्त इति वदति खलु अयस्कान्त इति नाम किमर्थमागतम् अयः नाम ऐरस् कान्त इत्युक्ते आकर्षति अयस्कान्तः पश्यतु कतिविधाः अयस्कान्ताः भवन्ति आधुनिकाः वदन्ति 45 एव अयस्कान्ताः सन्ति 45 वेरैटीस् आफ् मैग्नेट्स् सन्ति किन्तु भारतीय तथा नास्ति भारतीय उक्तवन्तः 90 प्रकाराः अयस्कान्तः 90 प्रकाराः 90 वेरैटीस् आफ् मैग्नेट्स् तत् कथं तत् नामानि उक्तवन्तः नाम एवमेव उक्तवन्तः भ्रामकं चुम्बकं चैव कर्षकं द्रावकं तथा एवं विधं रोमकम् इति एकं शब्दः चुल्लिका लवणं क्षम्यतां चुल्लिका नास्ति भ्रामकं चुम्बकं चैव कर्षकं द्रावणं तथा इति त्रयम् उक्तवन्तः तदेव रोमकान्तमेकं ते सामान्यतः आधुनिकाः उक्तवन्तः डया पारा फेरो इति द्विविध मैग्नेट्स् सन्ति डया पारा फेरो डया पारा फेरो इति उक्तवन्तः त्रिविधं मैग्नेट्स् सन्ति तत्रापि किमस्ति पुनः 3 कलर्स् भवन्ति 5 फेसेस् भवन्ति one phase first one phase 2 phase 3 phase 4 phase multi phase तथा वयं गणनां कृतवन्तः 3 into 3 9 तत्र पुनः फेस् पश्यन्ति चेत् 45 किम् आगच्छति अस्माकं भारतीयाः उक्तवन्तः न द्रावकं रोमकान्तमेव भ्रामकं